નમસ્કાર મિત્રો આવતીકાલે તેર છ બે હજાર ચોવીસ ને ગુરુવારના શુભ દિને શૈક્ષણિક સત્ર બે હજાર ચોવીસ પચીસ શરૂ થવા જઈ રહ્યું છે તો એ નિમિત્તે મંગલાચરણની ઈચ્છાથી આ મહિષાસુર મર્દીની સ્તોત્ર આપની સમક્ષ મૂકતા હર્ષની લાગણી અનુભવું છું અહીં આ સ્તોત્ર મૂકવાનું એક ઉદ્દેશ્ય એવો પણ છે કે જે લોકો આ સ્તોત્ર શીખવા ઈચ્છે છે એ પણ સરળતાથી સ્પષ્ટ ઉચ્ચારણના લીધે સમજી શકે અને શીખી શકે તો જોઈએ આપણે મહીષાસુર સ્તોત્રમ સ્તોત્ર મહિષાસુર મરદીની સ્તોત્ર अयि गिरिनन्दिनि नन्दितमे दिनिविश्वविनोदिनि नन्दिनुते गिरिवरविन्द्यशिरोधिनिवासिनि विष्णुविलासिनि जिष्णुनुते भगवति हे शितिकण्ठकुटुम्बिनि भूरिकुटुम्बिनि भूतिकृते जय जय हे महिषासुर मर्दिनी मर्नी रम्यकर्दि शैलसुते सुरवर वर्षिणि दुर्धर दुर्मुख दुर्मुखमर्षिणि हर्षरते त्रिभुवन पोषिण शंकरिण किल विषमोषिणी घोषरते धनुजनि रोषिणि दितिसुतरोषिणि दुर्मद सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अयि जगदम्ब मदम्ब कदम्ब वनप्रियवासिनि हासरथे शिखरी तुंग हिमालय श्रृंग निजालय मध्यगते मधु मधुरे मधुकैटभगंजि कैटभ कैट भंजिनी रासरते जय जय हे महिषासुर मर्दिनी रम्यक रम्यकपर्दि शैलसुते ऐषत खण्डविखण्डित रुण्डवितुण्डित शुण्ड गजाधिपते रिपु गज पराक्रम शौण्ड भृगाधिपते निज निपातित चण्ड भटाधिपते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते दुर्धर निर्जर शक्तिभृते चतुरविचारधुरीण महाशिवदूतकृत प्रथमाधिपते दुरीह दुराशय दुर्मति दानवदूतकृतान्तमते जय जय हे महिषासुरमर्दिनि रमनकपर्दिनि शैलसुते अयि दाय करे त्रिभुवन मस्तक शूल, शूल करे। दुमि दुमितामरदुन्दुविनादमुहुर्मुखरी करे। जय जय हे महिषासुर महिषासुरमर्दि रम्यकर्दी सुते ऐ निज निराकृत धूम्र विलोचन धूम्रशते समर विशोषित शोणित बीज समुद्भव शोणित बीज लते शिव शिव शुंभ निशुंभ तर्पित भूत पिशाचर जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते धनुरनुषङ्गरणक्षणसङ्ग परिस्फुरदङ्ग नटत्कटके कनकपिशङ्ग पृषत्कनिशङ्ग रसत्पटङ्ग हतावटुके बलक्षितिरंग रटत् वटुके जय जय हे मर्दिनी रम्यक पर्दिनि शैलसुते जय, जय जय जप्य जय जय शब्द परस्तुति तत्पर विश्वनुते झण जन जिंजिमि जिंकृत नूपुर शिंजित मोहित भूतपते नटितनटार्थनटीनटनायक नाटितनाट्यसुगानरते जय जय हे महिषासुर मर्दि रम्यक पर शैलसुते ऐ सुमन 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 सुमनोहर कांतियुते श्रित रजनी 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 रजनी, रजनी करभक्तृते सुनयन विभ्रमर भ्रमर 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 भ्रमराधिपते जय जय हे महिषासुरमर्दिनि रम्यक पर्दि सुते। महित महाहवल्लभतल्लिक वल्लित रल्लित भल्लिरते वल्लिक, पल्लिक मल्लिक जिल्लिक, बिल्लिक वर्गवृते श्रुतकृत समुल्ल समुल्लसितारुण तल्लज पल्लवते जय जय हे महिषासुरमर्दिनि रम्यकर्दिनि सुते। अविरल गण्डगलेत्तमतङ्गज पते। त्रिभुवन भूषण भूतकलानिधिरूप पयोनिधिराजसुते अयि तीजन लालस मानस मोहन मन्मथ सुते। जय जय हे महिषासुरमर्दि निरम्यक सुते। कमल दलामल कोमल कांति कला कलितामल सकल विलास कला निलय चलत कलहंस कुले अलिकुल संकुल कुवलय मण्डल मौलि मिल्वकुलालिकुले जय जय हे महिषासुरमर्दिनिरम्यकपर्दिनि शैलसुते करमुरलीरवीजितकूजित लज्जित कोकिल मिलित पुलिन्द मनोहर गुञ्जित रञ्जितशैल निकुञ्जगते निजगणभूतमहाशबरीगणरङ्गण सम्भृत केलिरते जय जय हे महिषासुरमर्दि निरम्यक टपीत दुकूल विचित्र मयूख तिरस्कृतचण्ड रुचे शुरासुर मौलि मणिस्फुरदंशूलसन्नखचन्द्र रुचे जितकनकाचल मौलि मदोर्जित निर्भर कुञ्जर कुम्भकुचे जय जय हे महिषासुर मर्दिनी निरम्यक पर शैल सुते विजित सहस्र करैक सहस्र करैक सहस्र करैकुते कृतसुर तारक संगर तारक संगर तारक सून सुते सुरत समाधि समान समाधि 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 सुजातरते जय जय हे महिषासुरमर्दिनिरम्यकपर्दिनिशैलसुते पदकमलं करुणानिलये वरिवस्यति योऽनुदिनं सुशिवे अयि कमले कमलानिलये कमलानिलयः स कथं न भवेत् तव पदमेव परं पदमित्यनुशीलयतो मम किं न शिवे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते कनकलसत्कलशीकजलैरनुषिञ्चति तेङ्गणरङ्गभुवं भजति स सुखानुभवं तव चरणं शरणं करवाणि मृडानि सदा मयि देहि शिवम् जय जय हे महिषासुर मर्दिनी शैलसुते तव कलम सकलम वदनेुमल सकल ननुकूलते पुरिंदु मुखी सुमुखी सुमुखीरसौ विमुखी क्रियते मम शिव नाम शिवनाम भवति कृपया कि न जय जय हे महिषासुरमर्दीम्यकपर्दीशलुते अयिदीन दयालुतया कृपयतया भवित मु जगतो जननी यथासि तथा सी रे यदुचित मंत्रुरिकुरुता दुरता पम्पाकुते जय जय हे मर्दिनी रम्यक पर्दिनि शैलसुते आ स्तोत्र दक्षिणभारतीय राग मो गवायके ऐ गिरि नन्दिनि नन्दितमे दिनि विश्वविनोदिनि नन्दि गिरिवरविन्दशिरोदिनिवासिनि विष्णुविलासिनि जिष्णुनुते भगवति हे क्षितिकण्ठकुटुम्बिनि भूतिकृते। जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि શૈલ સુતે અને બીજા પણ એક રાગ મંગાવી શકાય જેમ કે આપણા લોક સાહિત્યના રાગમાં અયગિરી નંદિની નંદી તમે દિની વિશ્વ વિનોદિની નંદી નુ તે ગિરિવર વિંદ શિરોદિની વાસિની વિષ્ણુ વિલાસિની ભગવતી હે શિતિ કંઠ કુટુંબિની ભૂરી કુટુંબિની ભૂતિ કૃતે મિત્રો આ સ્તોત્રને અહીં આપની સમક્ષ મૂકવાનો ઉદ્દેશ્ય એવો પણ છે કે જે મિત્રો આ સ્તોત્રને શીખવા ઈચ્છતા હોય એ મિત્રો અહીંયા સરળતાથી એના દરેક શબ્દને એ સમજીને સરખી રીતે ઉચ્ચારણ કરી શકે અને સૌથી સરળ રીતે આ સ્તોત્રને ગાઈ શકે ખૂબ ખૂબ આભાર ધન્યવાદ